साल से अधिक उम्र के सुप्रभातं नमस्कारः अहमस्मि नीतीश भारद्वाजः अत्र भवतां स्वागतम् एतस्मिन् जीडी न्यूज़ वार्ताप्रसारणे अथ मुख्यवार्ताः लोकसभा निर्वाचनस्य षष्ठम चरणस्य अद्य राष्ट्रिय राजधानी दिल्लीं समेत्य 6 राज्येषु 2 केन्द्रशासितप्रदेशयोः च 58 आसनेषु मतदानम् ओडिशा विधानसभायाः 42 आसनेषु भवेत् मतदानमद्य सप्तमाय अथ च अन्तिमचरणाय नैर्वाचनप्रचारः चरमं स्पृशति भाजपा दलस्य मुख्यप्रचारकः प्रधानमन्त्री नरेन्द्र मोदी अथ च सर्वेपि वरिष्ठनेतारः कुर्वन्ति अनारतं जनसभाः लोकसभा निर्वाचनस्य अन्तिमचरणाय विपक्षिदलैः अपि सजवं क्रियते प्रचारः कांग्रेस सपा बसपा आरजेडी आम आदमी पार्टी इति दलानि समेत्य समेषामपि विपक्षिदलानां नेतारः प्रचारे सन्ति सजवं संलग्नाः प्रधानमन्त्री नरेन्द्र मोदी डीडी न्यूज़ वाहिन्या समं कृतवान् संवादं विपक्षस्य भ्रष्टाचारमालक्ष्य आलोचितवान् उक्तवान् यत् विनैव कार्यं कुतः प्राप्नुवन्ति विपक्षिनेतारः एतादृशं धनवैभवम् उत्तरभारतं समेत्य देशस्य अधिकांशभागेषु भीषणोष्णप्रकोपः राजस्थाने प्रचण्डोष्णप्रकोपकारणात् 4 जनाः मृताः चिकित्सकाः अनावश्यकं गृहात् नैव गन्तुं जनाः परामृष्टाः अपि च रिमालाख्यः चक्रवातः श्वः पश्चिमबङ्गालं बाङ्ग्लादेशं च प्राप्नुयात् इति आशंका चक्रवातं सम्मुखीकर्तुं विधीयमानाः सज्जताः समीक्षितुं केन्द्रीयमन्त्रिमण्डलसचिवस्य राजीव गौबा इत्येतस्य अध्यक्षतायां समाचरिता राष्ट्रियापदा प्रबन्धनसमितेः मन्त्रणा अथ वार्ताः विस्तृतीकृताः लोकसभा निर्वाचनस्य षष्ठचरणे 6 राज्यानाम् अथ केन्द्रशासितप्रदेशद्वयस्य 58 आसनेषु अद्य प्रातः 7 मतदानं समारभेत एतेषु उत्तरप्रदेशस्य 14 हरियाणायाः 10 पश्चिमबङ्गालस्य 8 बिहार राज्यस्य 8 दिल्ल्याः 7 ओडिशाराज्यस्य 6 झारखण्डस्य 4 जम्मूकश्मीरस्य एकस्मिन् आसने मतदानम् अनुष्ठितं स्यात् एतस्मिन् चरणे आहत्य 90,000 प्रत्याशिनः स्पर्धन्ते यत्र 96 महिलाः अपि समाहिताः सन्ति एतस्मै षष्ठचरणाय भूयोपि 13 लक्षाधिकैकादशकोटि मतदातारः अनेकेषां केन्द्रीयमन्त्रिणां पूर्वमुख्यमन्त्रिणाम् अथ विपक्षिदलानाम् अनेकेषां वरिष्ठनेतॄणां राजनीतिकं भाग्यनिर्णयं करिष्यन्ति प्रधानमन्त्री नरेन्द्र मोदी लोकसभा निर्वाचनस्य अन्तिमचरणाय अद्य बिहार राज्ये 3 अथ उत्तरप्रदेशे 1 निर्वाचनसभां सम्बोधयेत् अत्र क्रमे सर्वादौ प्रधानमन्त्री बिहार राज्यस्य पटनास्थले 11 वादने तथा च प्रायः 1:30 काराकाट लोकसभासनस्य अन्तर्गतं रोहतास जनपदस्य टेहरी स्थले जनसभां सम्बोधयेत् एतदनन्तरं प्रधानमन्त्री मोदी तृतीयां जनसभां बक्सर इति जनपदस्य अहिरोली स्थले उद्बोधयेत् इत्थं बिहार राज्ये सभात्रयस्य आयोजनानन्तरं प्रधानमन्त्री मोदी उत्तरप्रदेशस्य गाजीपुरे जनमतं प्राप्तुं जनान् सम्बोधयेत् भाजपेति दलस्य वरिष्ठप्रचारकः प्रधानमन्त्री नरेन्द्र मोदी हिमाचलप्रदेशे पञ्जाबराज्ये च 4 जनसभां ह्यः कृतवान् अत्र क्रमे सर्वादौ प्रधानमन्त्री नरेन्द्र मोदी शिमलास्थले जनसभां सम्बोधितवान् ततः अनन्तरं च मण्डीतः भाजपेति दलस्य प्रत्याशिन्याः कंगना रनौत इत्येतस्याः समर्थने जनसभां विधाय पञ्जाब राज्यस्य जालन्धरस्थले जनसभायाम् उक्तवान् यत् साम्प्रतं देशः अपि अवगच्छति यत् यावत् कांग्रेस दलमस्ति तावत् समस्याः सन्ति यत्र च भाजपा दलमस्ति तत्र समाधानमस्ति आज देश भी समझ रहा है जब तक कांग्रेस है
समस्याएं समस्याएं समस्याएं, यही उसका सिलसिला है। जहां कांग्रेस है वहां समस्याएं हैं, और जहां बीजेपी है वहां समाधान है। और इसलिए पूरा देश एक स्वर से कह रहा है, देश ने नारा बुलंद किया है, 4 जून 4 जून 4 जून। भाजपेति दलस्य वरिष्ठः नेता अथ केन्द्रीय गृहमन्त्री अमित शाहः अद्य हमीरपुर कांगड़ा संसदीयक्षेत्रयोः प्रचारं कुर्यात्। अत्रान्तरे सः कांगड़ा ऊना इति स्थलयोः निर्वाचनजनसभाः समाचर्य कार्यकर्तृषु उत्साहं संरभेत्। तत्रैव अमित शाहः हमीरपुर संसदीयक्षेत्रतः भाजपेति दलस्य प्रत्याशी समर्थने निर्वाचनप्रचारं समाचरेत्। लोकसभा निर्वाचनस्य सप्तमे अन्तिमे च चरणे सकलानि अपि विपक्षिदलानि स्वीयदलपक्षे मतं प्राप्तुं सजवं प्रचारं समाचरन्ति। अत्रान्तरे कांग्रेस्दलस्य राष्ट्रीयाध्यक्षः मल्लिकार्जुन खड़गेः इत्येषः अद्य हिमाचलप्रदेशे जनसभां समाचर्य कांग्रेस्दलं समर्थने मतदानार्थं जनान् निवेदयेत्। तावत् कांग्रेस्दलस्य वरिष्ठप्रचारकः राहुल गान्धी पञ्जाबराज्यस्य अमृतसरे जनसभां सम्बोधयेत्। एतदतिरिच्य कांग्रेस्दलीया नेत्री प्रियंका गांधी अथ समाजवादी पार्टीति दलीया डिम्पल यादवः वाराणसीनगरस्य दुर्गाकुण्डतः रविदासघट्टं यावत् मार्गीयप्रचारं समाचर्य दलपक्षे जनसमर्थनं निवेदयेताम्। तत्रैव बहुजन समाज पार्टीति दलस्य प्रमुखा मायावती इत्येषा उत्तरप्रदेशस्य गोरखपुर संसदीयक्षेत्रे अद्य प्रचारं समारभेत्। प्रधानमंत्री नरेंद्र मोदी डीडी न्यूज़ वाहिन्या सह विशेषसंवादे उक्तवान् यत् ते हि दिवसाः गताः यदा सामान्यजनाः पीड्यन्ते स्म। अधुना प्रश्नः प्रक्ष्यते यत् भवान् धनार्जनं न करोति तर्हि एतावत् धनं कुतः आगतः? एक्सरे कैसे करवाएंगे सर? जहाँ तक एक्सरे का सवाल है, सरकार उनसे पूछेगी भाई कि बताइए भाई, आप कुछ कमाते धमाते हो नहीं तो इतने रुपये आए कहाँ से? सिर्फ आप उनके चुनाव के जो नामांकन पत्र है उसके अमाउंट का एनालिसिस करो ना। बहुत सारे नेता लपेटे में आएंगे सर। भाई कोई नेता ही पहले आने चाहिए। ये देश के सामान्य मानवियों को परेशान करने के जमाने चले गए। सबसे पहले ऊपर से ही होना चाहिए। सबसे पहले मोदी जवाबदेह होना चाहिए। प्रधानमंत्री मोदी खान मार्केट गैंग इति समूह विशेष विषये उक्तवान् यत् एतेषाम् एतदुद्देश्यमस्ति एते जनाः शाही परिवाराणां द्वारपालाः एव सन्ति। प्रधानमंत्री जी, अभी आपने खान मार्केट गैंग का जिक्र किया, क्या आपको लगता है ये सुधरे नहीं है इतने सालों में? ऐसा नहीं है जी, मैं वो बिगड़े हुए हैं ऐसा भी मैं नहीं कहता। उनका एक एजेंडा है और इस परिवार की ये सब दरबारी लोग हैं। छत्तीसगढ़ राज्ये नक्सलवादिनां विरोधे सुरक्षाबलैः महती सफलता प्राप्ता। अत्र सुरक्षाबलानां नक्सलीभिः समं सञ्जाते संघर्षे सैनिकैः 8 नक्सलवादिनः व्यापादिताः। घटनास्थलात् प्रभूतमात्रायां विस्फोटक इत्यादीनि वस्तूनि अपि प्राप्तानि। बंगालखात्याम् आसन्न चक्रवातस्य निवारणार्थं सज्जतानां समीक्षायै मन्त्रिमण्डलसचिवस्य राजीव गौबा इत्यस्य अध्यक्षतायां राष्ट्रियसङ्कटप्रबन्धनसमितेः उपवेशनम् अभवत्। सूचनानुसारं राष्ट्रियापत् प्रतिकारबलस्य 12 दलानि नियोजितानि। सेना, नौसेना, तटरक्षकबलानां साहाय्यदलानि अथ च जलपोतान् विमानानि च आपत्स्थित्यर्थं सज्जितानि सन्ति। मन्त्रिमण्डलसचिवः राजीव गौबा इत्येतेन अधिकारिभ्यः निर्देशः दत्तः यत् ते समुद्रात् धीवरान् निष्कासयन्तु अथ च संवेदनशीलक्षेत्रेभ्यः जनान् यथासमये एव निष्कासयन्तु। सभायाम् अस्यां पश्चिमबङ्गालस्य मुख्यसचिवः, केन्द्रीयगृहसचिवः, विद्युत्, दूरसञ्चार, नौकायान, जलमार्ग, प्राकृतिकवातेन्दन, मत्स्यविभागादीनां सचिवाः अथ च राष्ट्रियापत्प्रबन्धनप्राधिकरणस्य सदस्यसचिवं समेत्य गृहमन्त्रालयस्य वरिष्ठाधिकारिणः अपि उपस्थिताः आसन्।
आम आदमी पार्टी इति दलस्य राज्यसभा सांसदा स्वाति मालिवालस्य कथिताक्रमणप्रकरणे मुख्यमन्त्रिणः अरविन्द केजरीवालस्य पूर्वपरामर्शकस्य विभवकुमारस्य सङ्कटं वर्धमानमस्ति। दिल्ल्याः 30 हजारी न्यायालयेन विभवकुमारः 4 दिनानां न्यायिकनिग्रहे प्रेषितः। अधुना सः मे मासस्य 28 दिनाङ्कपर्यन्तं न्यायिकनिग्रहे एव स्थास्यति। दिल्ल्यारक्षिदलेन सः 18 दिनाङ्के गृहीतः आसीत्। कुवैत दलं विरुध्य जून मासस्य 6 दिनाङ्के आयोक्ष्यमाणायै विश्वकप क्वालिफाइंग मैच इत्येतस्यै स्पर्धायै भारतस्य 27 सदस्यात्मकस्य पादकन्दुकक्रीडकानां नामघोषणा सञ्जाता। भारतीय बैडमिंटन क्रीडिका पीवी सिन्धु इत्येषा अद्य मलेशिया मास्टर्स इति प्रतियोगितायाः उपान्त्यचक्रीयं द्वन्द्वं खेलिष्यति। एतस्मिन् क्रमे पीवी सिन्धु इत्येषा थाईलैंड देशीयां बुसानन इत्येतां सम्मुखीकुर्यात्। खेलक्रमे तावत् भारतस्य बाबूलाल हेम्ब्रोम इत्येषः संयुक्तराज्य अमेरिका देशे अनुवर्तमानायां यूथ वर्ल्ड वेटलिफ्टिंग चैंपियनशिप इति प्रतियोगितायां कांस्यपदकम् अर्जितवान्। एतेन जयेन सममेव बाबूलाल इत्येषः विदेशधरायां पदकविजेता झारखण्डराज्यस्य प्रथमः भारोत्तोलकः संवृत्तः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।